अथ द्वाविंशोऽध्यायः क्षेत्रमाहात्म्यवर्णनम्। नामधारक उवाच। श्रुतो गुणानुवादोऽपि हरेस्तृप्तिर्न मे गुरोः। अतीव वर्धते तृष्णा शश्वच्छ्रवणपानतः। भवाननलसो नूनमुदारतम एव मे। पूर्वश्रेयः प्रभावेन सङ्गतोऽस्ति कृपाकरः। सिद्ध उवाच। गुणानुवादक्षीराब्धेः कतिपासिकथामृतं। सच्चित्सुखस्य लीलानुरनन्तस्य परात्मनः। गुणान् कार्त्स्न्येन वक्तुं न क्षमः कोऽपीशितुस्त्वहम्। उच्चावचखगोड्डानन्यायाद्वक्ष्ये यथामति। स भीमामरजातीरविहारी भक्तवत्सलः। भक्ताधीनत्वमाश्रित्य सदा भूत्तन्मतानुगः। निराकारो निरीहोऽपि शुद्धसत्त्वस्वरूप्यजः। बुद्ध्या सङ्गत्य लीलार्थं स्वयं विश्वात्मकोऽभवत्। सर्वत्र स्थितिमां स्त्वेष पश्येयुर्मुनयो हि माम्। इति मत्वा त्रिधा भूत्वा त्रिषु लोकेषु संस्थितः। तत्रापि भुवि मे भक्ता भूयांसो मन्मयास्त्वहम्। तेषामगोचरोऽस्म्यस्मात् स्थेयं तत्रेत्यमंस्तसः। ततोऽत्र भगवान् भूमौ लीलाधाम्ना युगे युगे। भजतोऽनुभजत्येष श्रद्धा भक्तिप्रियः प्रभुः। किं वर्ण्यते भगवतो भक्तवात्सल्यमद्भुतं। परिपूर्णोऽपि सन्तृप्तो भोक्तुं भ्रमति तद्गृहे। अन्या अपि तु तल्लीलास्तादृश्यः सन्त्यनन्तशः। स्वकृते तु न ता विद्धि भक्तानुग्रहलक्षणाः। कलौ घोरेऽत्र नो भाग्यमुदितं हि युगे युगे। दुर्लभस्तपसापीश स्मृत्यैव सुलभोऽत्र नुः। स एष भगवांस्तत्र भक्ताधीनतयान्वहम्। निमन्त्रितो भक्तगेहे भिक्षान्नम्बुभुजे प्रभुः। दीपावल्युत्सवे सप्तप्रिया भक्ता जगद्गुरुं। स्वे स्वे गृहे नेतुकामा भिन्नवासाः समाययुः। भवन्तं नेतुकामोऽद्य दीपाल्यां पञ्चवासरम्। प्राप्तोऽस्म्यद्यैव गन्तव्यमित्येकैकोऽब्रवीद्गुरुम्। श्रीगुरुरुवाच। यूयं सप्तैक एवाहमेककालीन उत्सवे। सप्तग्रामेष्वेकदैव कथं मे गमनं भवेत्। एकत्रैकैकघस्रे वा गतिरेकैकसद्मनि। सम्भवेच्चेत्कृतं तद्वद्भवद्भिर्मे वरं द्विजाः। भक्ताधीनोऽस्मि मां यो यो नयेद्यास्यामि तत्र च। तच्छ्रुत्वान्योन्यं कलहं चक्रुर्नेष्याम्यहं त्विति। निःस्वोधनीति द्वैतान्मां मा पाहि ह्यसि भो समः। भूतमात्रेत एहीति प्रोक्त्वा ते पतिताः पुरः। निवार्यतान् सर्वगृहानेष्यामीत्युदितेऽपि ते। कैर्विश्वस्तव्यमित्यूचुर्भ्रान्ताः श्रीगुरुमीश्वरम्। भगवानपि तद्भावं ज्ञात्वैकैकं रहोद्विजम्। सस्मितास्य समाहूय प्राहोदारगिरामुदा। न वाच्यं क्वापि तेऽद्यैव गृहमेष्ये चरेत्यथ। तेऽपि सप्तैव मन्योन्यमशंसन्तो ययुर्गृहान्।
तत्रत्यैः क्व भवान्याति नो हि त्वेत्युदितेऽत्र तु तिष्ठामीति प्रभुः प्रोक्त्वाष्टौ ग्रामानेकदाभ्यगात् स्थलेषु वासपञ्चाहमष्टस्वपि जगन्मयः लौकिकैकस्वरूपेण ततोऽस्थात्सङ्गमे प्रभुः स्वाद्वन्नशाटीकन्त्राणपादुकार्पणसेवनैः सन्तोषितः स भगवान् भक्तैरापमुहुर्मठम् पुनः सर्वेऽपि ते प्राप्ताः कार्तिक्यां तु परस्परम् ऊचुर्मेधाम्नि पञ्चाहं दीपाल्यां संस्थितो गुरुः तत्रत्या अपि तं प्राहुः पञ्चाहं क्वापि नो गतः अत्रैव प्रभुरस्माभिर्दीपावल्युत्सवं व्यधात् मृषा मृषेति चान्योन्यं तदा प्रलपतो विभुः तान् प्राह तूष्णीं स्थेयं भोः सर्वत्राहं गतः खलु तदा ते चकिताः सर्वे तुष्टुवुर्नतकन्धराः भगवंस्ते परम्पारं महिं नो जानतां हिनः कथं लौकिकवाचस्त्वं स्तोत्रपात्रो भविष्यसि श्रुतवाचामपि ब्रह्मन् न गुहाशय संस्थित विश्वव्यापकतेऽनन्तदिव्यं जन्मक्रियाप्यज नान्यार्थं नो मृतत्वार्थमवतारप्रयोजनं श्रूयते दृश्यते दो यत्त्वन्मायेयं दुरत्यया मा वृणोत्विति भो श्रीमन् देहि नो दक्षिणां वराम् इत्युक्त्वा प्रणतिं चक्रुस्तान् सन्तोष्य जगत्प्रभुः सर्वान् प्रस्थापयामास स्वं स्वं धामापि ते ययुः एवं स भगवान् नूनं पूर्णः सच्चित्सुखात्मकः भक्ताधीनतया चेष्टा दुर्विभाव्या व्यधादिह जात्याचारवयोरूपविद्यार्थगुणपौरुषं नापेक्षते हि भगवान् श्रद्धाभक्तिप्रियः प्रभुः शृणु चित्रं प्रवक्ष्यामि कश्चिच्छूद्रो गुरुप्रियः दास्येनैवैहिकान् भोगान् भुक्त्वान्ते मुक्तिभागभूत् कृषीवलः स तु सदा स्वकर्मासक्त एव तं स्वक्षेत्रादामठं यान्तं न नाम प्रत्यहं गुरुं तद्गमागमसौख्यार्थं प्रत्यहं सङ्गमायनम् अपास्यकण्टकाश्मादीन् सुगमं विशदं व्यधात् नत्वा पूर्ववदायान्तं मुदा तद्गतमानसः कृषिं चकार तं दासं पृच्छति स्मैकदा गुरुः सदा मेऽग्रे कुतः शूद्रपतस्येतेन किं वद साध्यं किं तेऽस्ति मनसि तदद्योद्घाटयाखिलम् शूद्र उवाच भजामि सुखकामस्त्वां क्षेत्रं ते कृपयाखिलं मनोज्ञं भाति तत्प्रेक्ष्य नोपेक्ष्यः पादजोऽप्यहं तदा सस्मितमीशोऽपि सर्वं क्षेत्रं विलोक्य तत् आप्रादुर्भूतसस्यं तं प्राहद्राक्षिन्ध्यदोऽखिलं विश्वासो मेऽस्ति वाक्ये चेच्छिन्धि मे यावदागमः इत्युक्त्वा सङ्गमं गत्वा प्रभुः कर्मान्हिकं व्यधात् गत्वा शूद्रोऽपि पत्येतु प्राह निश्चित्य ते करं क्षेत्रं देहीति सप्राह नेदं साध्वद्यकर्षक शश्वत्प्रार्थ्य परुदत्तद्विगुणं भागमङ्घ्रिजः दातुं निश्चित्य जग्राह प्रमापत्रमतोऽपि सः आहूयाथार्थलुब्धान् स लोकान् यावच्छिनत्ति तत्
सापत्या क्षेत्रमेत्यद्राग्वारयामास तं वधूः निधास्तोत्राणि माछिन्धीति वदन्त्यास्स कैशिके चूर्णप्रतिनिधीकृत्य पद्धूलिं पुनराच्छिनत् स नोन्मत्तस्तु भरतप्रह्लादकविभीषणैः मातापितृग्रजास्त्यक्ता गुर्वर्थे का कथान्यतः सा गत्वेषं रुदत्यूचे मुण्डिवाक्यानुवर्त्यहो क्षेत्रं छिनत्ति ते पक्वं प्रमत्तस्तं निवारय निवारणाय सोऽप्येकं दूतं प्रेरयदेत्यसः तस्मै गम्भीरया वाचा स्वामी वाक्यं शशंसः तं प्राह शूद्रोऽपि पत्ये शंसारब्धोद्यमस्य तु पारं यास्येनो बिभेमि तत्प्रमालिपिरस्त्यसौ दूतोऽप्यागत्य पत्ये तु तस्माच्चष्टे ब्रवीत्सतां शूद्र्यन्यथा कथं वाक्यं कार्यं सोऽप्यर्थधान्यवान् तच्छ्रुत्वा सा रुदत्यापक्षेत्रसीमां सुतान्विता तच्छूद्रोऽप्यखिलं छित्त्वा गुर्वागममचिन्तयत् कृत्वाप्याह्निकमागच्छन् छातं सर्वमवेक्ष्यतं प्रणतं प्राह किमिदं कृतं साहजिकोक्तितः यदन्येन हृदापि दृक्कर्तुं शक्यं न भुव्यदः कर्माद्य दुष्करं निन्द्यं त्वया कृतमतः परं कुतस्ते भविता वृत्तिर्दास्यसीशाय किं वद अपक्वं हरितं सर्वं सस्यमेतद्वृथा गतं सप्राहोक्तं कथमपि श्रुतवत्सद्गुरोर्वचः तन्मेऽपि फलदं जन्म दत्तं येन स वृत्तिदः भक्तिश्चेदुक्तवद्भूयात्त इत्युक्त्वा ययौ गुरुः सोऽप्यापस्वगृहं धीरो ध्यायन् हरिपदाम्बुजं कालेनाल्पीयसा सूर्य इते मूलर्क्षमम्बुदः ववर्षच्छिन्नमपि तद्यावनालाद्यवर्धत प्रादुर्भूतानसम्भाव्यानङ्कुरानभितोमितान् दृष्ट्वा जह्लादिरे सर्वे शूद्र्यप्यत्यन्तहर्षिता पत्युः पादौ सकारुण्यं गृहीत्वा गद्गदाक्षरा बभाषे गुरुभक्तोऽसि मम मन्तून् क्षमस्व भोः तथेत्युक्त्वा तया शूद्रः प्रपूज्य क्षेत्रपं गुरुं यान्तं क्षेत्रं दर्शयित्वा प्रणतो वाक्यमब्रवीत् अङ्घ्रिचिन्तामणिर्वाक्यं सुधास्पर्धिदयानिधे ज्योतिर्मयं न वेत्यन्धो घूकोर्कमिव धाम ते दृष्टं समूढपुण्येन धाम ते दिव्यमद्भुतं कृतकृत्योऽस्म्यतो देव मां माधोक्षज विस्मर तमाह श्रीगुरुः शूद्र धन्योऽस्य वरवर्णते परितुष्टोऽस्मि दास्येन नूनं सद्गतिभाग्भव दुराचारोऽपि यदि चेत् सेवते मामनन्यधीः स तु साधुर्हि तस्मात् त्वं स्वाचारो भक्तिमान् मयि अतस्ते दत्तमेतत्तु निवसेत् त्वत्कुले मले अचला कमला दास्यं मदीयं चाप्यसंशयम् इत्युक्त्वा गाद्गुरुः सोऽपि गत्वेषं प्राह निश्चितात् अधिभागं प्रदास्येते यतो धान्यर्धिरद्भुता सप्राह नान्यथोक्तिर्मे प्रसादात् सद्गुरोस्त्वियं लब्धा धान्यर्धिरनयं न स्पृशाम्यर्पयोक्तवत् परिपक्वं ततो दृष्ट्वा सस्यं छित्त्वा न यद्गृहं कामं शेषं जनेभ्यो दादमितं धान्यमुत्तमं
बहवो लेभिरे धान्यं प्रकामं सोऽपि सद्गुरोः कृपया परया भूत्वा श्रीमान् सेवेति नीचवत्। तत्रेदृश्यः प्रभोर्लीलाः कतिवृत्तास्तु कृत्स्नशः न ज्ञाताः कैरपि पुरं मन्ये धन्यतमं तु तत्। नामधारक उवाच सत्तमाश्रितकाश्यादिक्षेत्रेषु भुवि सत्स्वपि प्रीत्यो वासकुतस्तत्र भगवान् मे वदस्व तत्। सिद्ध उवाच तत्र तीर्थान्यनेकानि देवा अप्यखिलाः खलु जगन्निवास उद्वीक्ष्य तस्थौ ध्रुवमधोक्षजः मन्दधीभिस्तु तीर्थानि तिष्ये ज्ञातानि तान्यतः गुरुः प्राहैकदा लोकं पावनानि प्रदर्शयन् काशीं जिगमिषो लोक सर्वतीर्थानि चात्र तु दर्शयामीति तान् प्रोक्त्वा तीर्थान्याह सदर्शयन् सङ्गमोऽयं प्रयागोष्ठौ तीर्थान्यत्र तु षट्कुले त्रिवेणी सङ्गमोऽयं तु पापघ्न्यमरज्येष्ठदा जीवनायेष दत्तेन्द्रनीयमानसुधाघटात् युद्धे जालन्धरहत देवानाममृतं च्युतं किञ्चिच्युतादपि महाप्रवाहोऽत्रामरत्वदः कालमृत्युभयाघघ्नी जातैषामरजाततः मनोरथाख्यं तीर्थं तु कल्पद्रुवश्वत्थसन्निधौ सन्तोषतीर्थमग्रेऽत्र रुद्रो विश्वेश्वरः स्वयम् वामहस्तेन नन्द्यण्डं धृत्वाङ्गुष्ठं च तर्जनीं संस्थाप्य शृङ्गयोर्मध्यात् कृतशैवी प्रदक्षिणः पश्येद्यदीशं मर्त्योऽपि देववच्छ्रीष्टयुग्भवेत् साक्षात् काशीयमीशेन विहिता भक्ततुष्टये जीवन्मुक्तोऽत्र शैवः प्राग्लोके जड इतीरितः येनाहि वज्जनो भोगा विषं स्त्रीशववन्मताः कदाचित् स सदा युक्तः प्रमाथीन्द्रियसंयमी बन्धूनाहात्र काशीयं त ऊचुर्दर्शयाद्यनः सदध्यावीशमीशोऽपि तदैत्याहेप्सितं वद सप्राहाद्यत्वया सार्धं काशीं संस्थापयध्रुवां तथेत्युक्त्वेश्वरोगात्तज्जलान्तः कुण्डमुत्तमम् उद्भूतं तत्र विश्वेशमूर्तिराविरभूत् क्षणात् काश्यां चिह्नानि यान्यत्र जातान्यालोक्यतानि सः स्वजनान् दर्शयित्वोचे काशीयं क्वापि यातनो प्रत्यब्दं पूजयित्वा नो विठ्ठलं कुलदैवतं काशीयात्रात्र कर्तव्या सर्वाघघ्नीप्सितार्थदा तस्मात् काशीयमित्यस्मिन् गुरौ ब्रुवति तत्क्षणं पूर्वाश्रमस्वसारत्नानाम्नी प्राप्य न नामतं तामाह श्रीगुरुः प्रोक्तस्मृतिस्तेऽस्ति न वा वद सापि स्मृत्वा तदा स्वाङ्गं कुष्ठीभूतं ददर्शः तां खिन्नां प्रणतां प्राह प्रभुः पापं भवान्तरे चेद्भोक्ष्यसेऽत्र कुष्ठं द्रागपैत्यं हः प्रयत्नतः सा प्राह मातृकुक्षौ मे यथेतो न भवेत् स्थितिः तथैव भवता कार्यं नान्यज्जाने परात्पर गुरुः प्राहाघहृत्तीर्थे त्र्यहं स्नानाच्छिवान्तिके सप्तजन्मार्जितां होऽपि नश्येत् कुष्ठस्य का कथा
सापि तत्रत्यः स्नानाद् भूत्वा कुष्ठोनितामला मठं निर्माय तत्रैव स्थिता मुक्ता बभूवः। गुरुस्त्वग्रेघहृज्जम्बुद्वीपस्थाखिलतीर्थवत् कोटितीर्थं दर्शयित्वा प्राहेदं सकलाघहृत्। क्रान्तिपर्वग्रहेष्वत्र स्नानदानजपादयः अक्षय्यानन्तफलदा अकुत्सितहृदां नृणाम्। गयावद्रुद्रपादाख्यं तीर्थं त्वग्रेगयोक्तवत् कृध्वं कर्मात्र कृष्णाग्रे चक्राख्यं द्वार्वती समं। द्वारकोक्तवदाचीर्णात् फलं तस्याश्चतुर्गुणं स्नानाज्ञानी भवत्यत्र पतितोऽप्यस्थिचक्रवत्। गोकर्णवद्ग्रामपूर्वभागः कल्लेश्वरोऽत्र तु महाबलेशवत्तीर्थं मन्मथाख्यं सुसिद्धिदम्। नभस्य खण्डाभिषेकादूर्जे दीपोत्सवात् स तु अक्षय्यफलदो दद्यात् सर्वसिद्धियुतामृतम्। एवं शशंसाखिलतीर्थयात्रां तेऽपि प्रहृष्टाश्च तथैव चेरुः। एतादृशं क्षेत्रमिदं वरीयो विज्ञाय विज्ञानमयात्मकोऽस्थात् म्लेच्छं समुद्धृत्य ततोऽखिलात्मा तत्र स्थितो भाविककामधेनुः। प्रत्यक्ष ईशोऽपि न दृश्यते साववित्तमोन्धैररुणो यथान्धैः। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते भक्तियोगे क्षेत्रमाहात्म्यवर्णनं नाम 22 अवधूत।